भवाय च रुद्राय च नमः धर्माय च पशुपते च नमो नीलग्रीवाय च दिगन्ताय च नमः कपतिने कृतकेशाय च नमः सहस्राताय च तत्सन्मने च नमो गिरिजाय च विविताय च नमो मीलोटमाय च कुमते च नमः स्वाय च वामनाय च नमो बृहते च वर्गीयते च नमः वृद्धाय च वृते च नमः ज्ञाय च पदमाय नमः तुवेचार्याय नमः दिग्याय दिव्याय नमः उर्म्याय च वदन्याय नमो नादयाय च त्याय नमः देताय गणेशाय नमः पूज्याय च पद्याय नमः मध्यमाय च वल्लभाय नमः जन्याय पद्याय नमः लोभ्यापदिताय नमः याम्याय चेम्याय नमः लोक्याय वदन्याय नमः ओद्याय कल्याय च नमः वन्याय गजाय नमः दर्भाय पदिताय नमः दुकेटाय च दूताय च नमः दूराय च वेदिने च नमो विलमने च कवचने च नमो परमिने च मरुदिने च नमः लुताय दुर्दयनाय च नमो दुन्दुभ्याय च अनन्याय च नमो दिग्रवे परमिताय नमः निगञ्जने च कुतिमते च नमः दिग्ने कवे च युद्धने च नमः दायिताय रुधर्मणे नमः रुद्यापत्याय नमः गाढाय नित्याय नमः गुल्याचार्याय नमो नादयाय वेदन्ताय नमः गोप्याय च वट्याय नमः विद्याधव्याय नमः